हगुंसः शुचिषद्वसुरन्तरिक्षसद्धोता वेदिषदतिथिर्दुरोणसत् नृषद्वरसद्धृतसद्व्योमसद् अब्जागोजारतजा अद्रिजारतं बृहत् हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधारपृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेम सशिरा जातवेदाः अक्षतं परमं पदं वेदानागुंसिरमुत्तमं जातवेदसे शिरसि माता येष ते रुद्रभागस्त्वं जुषस्व तेनावसेन परो मूजवतीतो ह्यवततधन्वा पिनाकहस्तः कृत्तिवासाः सगुं सृष्टजित्सोमपाबाहुषर्जूर्ध्वधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारथेन रक्षोहमित्रागुम् अपबाधमानः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत् सर्वोऽह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु।